नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। नीट प्रश्नपत्र उपक्रमे स्थानभ्रष्टस्य धर्मेन्द्र प्रधान महोदयस्य स्थाने केन्द्रसर्वकारः श्री प्रह्लाद जोशी महोदयं शिक्षामन्त्रित्वेन नियुक्तवान्। भूतपूर्व शिक्षामन्त्रिणः श्री धर्मेन्द्र प्रधान महोदयस्य त्यागपत्रं राष्ट्रपतिना श्रीमती द्रौपदी मुर्मू महोदयया अंगीकृत पश्चात्तले शनिवासरे एव श्री प्रह्लाद जोशी महोदयस्य निर्णयं केन्द्रसर्वकारः अकरोत्। वर्तमानकाले भक्ष्य सार्वजनीन वितरण नव पुनरुपयोग ऊर्ज मन्त्रिपदम् आवहन् अयं कर्णाटकराज्ये धारवाड मण्डले लोकसभा सदस्यः भवति। नीट प्रश्नपत्र उपक्रमे कॉक्रोच जनता संघदलानां प्रधान प्रक्षोभावश्यकता भूतपूर्व शिक्षामन्त्रिणः धर्मेन्द्र प्रधान महोदयस्य स्थानत्यागमेव आसीत्। यदि त्यागपत्रं न समर्पयति तर्हि दिल्ली राज्यात् पार्लिमेंट मन्दिरं प्रति पथसञ्चलनं नयेत् इति भीषणेः पश्चात्तले एव झटित्येव धर्मेन्द्र प्रधान महोदयस्य त्यागपत्र विषये निर्णयः करोति स्म। केरल सर्वकारस्य शतदिनकर्मपद्धतेः भागभाक्त्वे सम्पत्स्यमानानां विविधपद्धतीनां प्रारम्भः भक्ष्यवितरणसङ्घेन आविष्कृतः अस्ति इति भक्ष्यमन्त्री श्री अनूप जैकब महोदयः प्रास्तौत्। अर्धलक्षं रेशन कार्ड स्वामिभ्यः आगामिनि मासादारभ्य निःशुल्कभक्ष्यवितरणं कर्तव्यं। पद्धतेः उद्घाटनं मुख्यमंत्री श्री वी.डी. सतीशन् महोदयः निर्वक्ष्यति च। आगामिनः मासादारभ्य सर्वेषु रेशन भक्ष्यवितरणकेन्द्रेषु मृत्तैलवितरणं करिष्यति। भक्ष्यवस्तुवितरणयानस्वामिनां शिष्टसंख्यावितरणं च करिष्यति। सेप्टेम्बर् मासादारभ्य नवदार्घास् आयोजयति च इति भक्ष्यमन्त्री प्रस्तौति स्म। धन्यवादः।